ॐ श्रीगणेशाय नमः। अथ श्री विष्णुभुजङ्गप्रयातस्तोत्रम्। चिदंशं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अदिग्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासेन मोङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम् सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशम् स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम् लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम् सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताङ्ग्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम् स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा देवतो मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि त्वयोदासितव्यम्। कफव्याहतोष्णोपणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु। मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। सम्मोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंशं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्म यं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अदिग्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासेनमोङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम्। सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम्। लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम्। अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम्। सुरत्नाङ्गदैरन्वितं बाहुदण्डैः चतुर्भिश्चलत्कङ्कणालङ्कृताङ्ग्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम्। स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः। दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोबणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम् विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्म यं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अधिक्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्नि बिम्बार्धमध्ये समासेन मोङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम्। सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशम् स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम्। लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम्। अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम्। सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताङ्ग्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम्। स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको। गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मांसं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोबणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्थिबन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंशं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्म यं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम्। अदिग्देशकालव्यवच्छेदनीयं त्रैवक्ति यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्नि बिम्बार्धमध्ये समासेन मोङ्कर्णिके चाष्टराब्जे। समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम्। सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशम्। स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम्। लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम्। अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम्। सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताङ्घ्रैः। उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम्। स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः। दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या। कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि त्वयोदासितव्यम्। कफव्याहतोष्णोबणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थां बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम्। अधिक्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासेन मोङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम्। सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम्। लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम्। अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम्। सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताङ्ग्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम्। स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः। दुरापं नरो याति संसारपारम् परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोपणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम्। अधिक्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासेन मोङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम्। सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम्। लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम्। अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम्। सुरत्नाङ्गदैरन्वितम्। कङ्कणालङ्कृताङ्ग्रैः उदारोदरालङ्कृतं पीतवस्त्रम् पदद्वन्द्वनिर्धूतपद्माभिरामम् स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः दुरापं नरो याति संसारपारम् परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मांसं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोऽवणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम् विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्म यं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अधिक्देशकालव्यवच्छेदनीयं त्रयीवक्ति यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासेन मोङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम्। सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम्। लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम् सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताङ्ग्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम् स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोबणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम्। अधिक्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासेन मोङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदा। सच्चिदानन्दसंवित्स्वरूपम् सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशम् स्फुरत्पुण्डरीकाभिरामायताक्षम् समुत्फुल्लरत्नप्रसूनावतंसम् लसत्कुण्डलामृष्टगण्डस्थलान्तम् जपारागगोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालम् महोरस्फुरत्कौस्तुभोदारहारम् सुरत्नाङ्गदैरन्वितं बाहुदण्डैः चतुर्भिश्चलत्कङ्कणालङ्कृताङ्घ्रैः उदारोदरालङ्कृतं पीतवस्त्रम् पदद्वन्तनिर्धूतपद्माभिरामम् स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोबणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम्। अधिक्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते। गुणाहस्करे वह्नि बिम्बार्धमध्ये समासे नमो कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरतुल्यद्युतिं दुर्निरीक्षम्। न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम्। सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशम्। स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम्। लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम्। अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम्। सुरत्नाङ्गदैरन्वितं बाहुदण्डैः चतुर्भिश्चलत्कङ्कणालङ्कृताङ्ग्रैः। उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम्। स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रियास्वः। दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या। कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोबणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थां बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं। जगज्जीवनं ज्योतिरानन्दरूपम् अधिदेशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासे नमो कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम् न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम् सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसम् लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम् सुरत्नाङ्गदैरन्वितं बाहुदण्डैः चतुर्भिश्चलत्कङ्कणालङ्कृताङ्ग्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम् स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रियास्वः दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रियासातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम्। जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च। अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोपणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम्। विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति। यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्म यं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अदिग्देशकालव्यवच्छेदनीयं त्रैवक्त्यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मिके शक्तियुक्ते गुणाहस्करे वह्नि बिम्बार्धमध्ये समासे नमोऽङ्कर्णिके चाष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरितुल्यद्युतिं दुर्निरीक्षम् न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपम् सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसं लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागगोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम् सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताङ्घ्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्तनिर्धूतपद्माभिरामम् स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रिया स्वः दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया सातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोके गृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहम् जरेयं पिशाचीव हा जीवतु मे वसामत्ति रक्तं च मासं बलं च अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम् कफव्याहतोष्णोपणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धाम् विचिन्त्याहमत्यामसङ्ख्यामवस्थाम् बिभेमि प्रभो किं करोमि प्रसीद। लपन्युच्यतानन्त गोविन्द विष्णु मुरारे हरे नाथ नारायणेति यथानुस्मरिष्यामि भक्त्या भवन्तं। तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेजस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे। समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजन्त्युत्तत्वाम्।